नमस्कार मित्राणि शुभसन्ध्या। OSST इति विंशति-द्वाविंशतिवर्षस्य ये छात्राः सन्ति तेषां कृते एतत् सत्रम् अत्यन्तं महत्त्वपूर्णं भवति। इतः पूर्वं वयं संस्कृतशिक्षणस्य उद्देश्यं किम् अस्ति तस्मिन् विषये चर्चा कृतवन्तः आसन्। अद्य वयं चर्चां कुर्मः शिक्षण उद्देश्यानां सम्पर्के। अत्यन्तं महत्त्वपूर्णं भागं भवति। यदि भवन्तः विगत CHT परीक्षां पश्यन्ति तत्र एकः प्रश्नः एतस्मात् सन्दर्भात् आसीत् एव। अतः अत्यन्तं महत्त्वपूर्णं भवति, यतोहि सिलेबस् मध्ये भवति। केवलं OSST इति दृष्ट्या न, भवन्तः CHT निमित्तमपि एतत् सत्रमपि अथवा अत्रापि अध्ययनं कर्तुं शक्नुवन्ति। तर्हि प्रारम्भं कुर्मः, जानीमः अस्माकं शिक्षणस्य कानि कानि उद्देश्यानि भवन्ति। यदि नूतनाः सन्ति चेत् सब्स्क्रैब् इत्यादिकं कर्तुम् अर्हन्ति, किन्तु यदि संस्कृतशिक्षकस्य नियुक्तिसम्पर्कीयसूचनाः प्राप्तुम् इच्छन्ति चेत् अत्र इन्स्टाग्राम् मध्ये निश्चयेन प्रविशन्तु। पुनश्च एतस्य विषयस्य यदि PDF भवन्तः प्राप्तुम् इच्छन्ति तर्हि PDF निमित्तम् अत्र टेलिग्राम् मध्ये निश्चयेन प्रविशन्तु। तर्हि आरम्भं कुर्मः एव। अहं गतदिने अपि उक्तवान् आसं शिक्षण उद्देश्यं सम्पर्के। शिक्षण उद्देश्यस्य लक्ष्यद्वयं भवति। एकं भवति व्यावहारिककौशलप्राप्ति। व्यवहारे यथा सः उत्तमकुशलतां प्राप्स्यति तदेकम् अस्माकं लक्ष्यमस्ति। पुनश्च शिक्षणद्वारा अथवा शिक्षाग्रहणद्वारा सः समाजे यथा प्रभाव उत्पादनं करिष्यति तदपि अस्माकं द्वितीयं लक्ष्यं भवति। इत्युक्ते उद्देश्यद्वयम् इति वक्तुं शक्नुमः। व्यावहारिककौशलता, व्यवहारं स यथा एव करिष्यति सम्यक् रूपेण, अर्थात् यथा एकः शिक्षितः जनः व्यवहारं करोति तथा एकः अशिक्षितः जनः व्यवहारं न करोति। उभयोः व्यवहारमध्ये सम्पूर्ण भिन्नता भवति। अतः वदति शिक्षणद्वारा वयं व्यवहारेषु कुशलतां प्राप्तुं शक्नुमः। पुनश्च शिक्षणद्वारा वयमपि समाजे स्वस्य प्रभावम् अपि उत्पादयितुमपि शक्नुमः एव। अतः एतद्द्वयम् अत्यन्तं महत्त्वपूर्णं भवति एव। उद्देश्यमिति शब्दस्य अर्थं किं भवति एकवारं पश्यन्तु। उद्देश्यमिति पश्यामः चेत् संस्कृतशिक्षणस्य तु उद्देश्यं किं तद् भिन्नं भवति। तस्मिन् विषये वयं चर्चां कृतवन्तः आसन् पूर्वस्मिन् वीडियो मध्ये। अत्र उद्देश्यमिति शब्दस्य अर्थं भवति उत् उपसर्गपूर्वकम्। एतत् उद्देश्यं शब्दे के शब्दाः सन्ति पश्यन्तु। अत्र उत् उपसर्गः भवति, दिस् धातुः अस्ति, पुनश्च ण्यत् प्रत्ययः भवति। एतत् त्रयाणां योजनेनैव उद्देश्यमिति शब्दस्य एव किं भवति निर्माणं भवति। उद्देश्यमिति पदस्य एव सृष्टिः भवति एव। उद्देश्यमिति शब्दस्य अर्थं यदि वयं पश्यामः दिशानिर्देशकरणम् इति। अर्थात् उद्देश्यमिति शब्दस्य अर्थं भवति एकं कार्यं प्रति यः दिशां दर्शयति अर्थात् मार्गं दर्शयति तदेव भवति उद्देश्यमिति। दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति च, एतदेव भवति अस्माकम् उद्देश्यमिति शब्दस्य अर्थं भवति। अर्थं दिशां दर्शयति, दिशामर्थात् सम्यक् मार्गं दर्शयति, पुनश्च लक्ष्यं प्रति प्रेरयति। लक्ष्यं भवतः लक्ष्यं कुत्र अस्ति तदर्थमपि तस्मिन् क्षेत्रे अपि प्रेषयति। अतः वदति उद्देश्यमिति शब्दस्य दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति च। शिक्षण उद्देश्यस्य नाम मुख्यतः भागत्रयः बिन्दवः सन्ति। एकं भवति दिशा, व्यवस्थितपरिवर्तनम्, अनन्तरं क्रिया। अतः उद्देश्यानां निर्धारणसमये विवेकमाध्यमेन एव करणीयं। यदा कदापि वयम् अस्माकं लक्ष्यं प्रति गच्छामः अथवा लक्ष्यसाधनार्थं गच्छामः तस्मिन् समये किं भवेत्, सर्वदा विवेकमाध्यमेन चिन्तयित्वा एव करणीयं। यथा अत्र सामान्यरूपेण वदामि, दिशा इत्युक्ते किम् अस्ति पश्यन्तु। भवतां लक्ष्यं जीवनस्य कदाचित् भवेत् संस्कृतशिक्षकः इति। अतः भवन्तः किं कुर्वन्ति, तदर्थं दिशा मार्गं पश्यन्ति। प्रारम्भिकसमये शिक्षाशास्त्री करणीयः। अतः भवन्तः किं कुर्वन्ति, प्रारम्भिकसमये शिक्षाशास्त्री कुर्वन्ति। शिक्षाशास्त्री परं किं पश्यन्ति, अत्र OSST क्लियर् करणीया अस्ति। अतः OSST परीक्षायां लिखन्ति। परवर्ती समये किम् अस्ति, CHT अपि लेखनीयम् अस्ति। अतः CHT परीक्षां निमित्तमपि भवन्तः सिद्धतां कुर्वन्ति। एतत् सर्वं भवति दिशा। तत्र आवश्यकता व्यवस्था अपि करणीया अस्ति। यथा शिक्षाशास्त्रनिमित्तं भवन्तः किं कुर्वन्ति, स्वाध्यायं प्रारम्भं कुर्वन्ति, तत्र शिक्षाशास्त्री प्राप्नुवन्ति, तत्र या क्रिया अस्ति एव तत्सर्वं क्रियां भवन्तः कुर्वन्ति एव। यथा व्यवस्थापरिवर्तनम् इत्युक्ते यत्र यत्र आवश्यकता अस्ति तदनुगुणं भवन्तः शिक्षाशास्त्रे यत् सिद्धतां तद् कुर्वन्ति। OSST निमित्तं यत् किमपि पुस्तके इत्यादीनि क्रेतव्यानि तानि सर्वाणि क्रीण्वन्ति भवन्तः। अनन्तरं किं क्रिया इत्युक्ते तत् कार्यम् अर्थात् पठन इत्यादिकं शिक्षाशास्त्रे पठनं समाप्तं कुर्वन्ति। तस्मिन् समये OSST CTET इत्यादि अपि भवन्तः क्लियर् कुर्वन्ति। इत्युक्ते एतत् सर्वं भवति क्रिया इति भवति एव। नाम किं भवति, संस्कृतशिक्षणमिति नास्ति। शिक्षणस्य उद्देश्यानां यदा वयं निर्धारणं कुर्मः तस्मिन् समये तत्र पक्षत्रयं भवति। एकं भवति ज्ञानात्मकपक्षः, अन्यमेकं भवति भावात्मकपक्षः,
अपरम् एकं भवति मनोगत्यात्मकपक्षः। संस्कृतशिक्षणक्षेत्रे इत्युक्ते भाषाशिक्षणक्षेत्रे एतत् द्वयं भवति त्रयं भवति, किन्तु अत्र मनोगत्यात्मकस्थाने किं भवति, कौशलात्मक इति भवति। अस्तु, नाम इदानीं पश्यामः एव शिक्षणस्य एव ये खलु अस्माकं भागत्रयं तेषां विषये चर्चां कुर्मः एव। प्रारम्भिकसमये ज्ञानात्मकपक्षः इत्युक्ते ज्ञानस्य ग्रहणं, भावात्मकपक्षः इत्युक्ते प्रभावोत्पादनं, मनोगत्यात्मक इत्युक्ते प्रेरणाप्रदानम्। एतत् त्रयमेव अस्माकं किं भवति, शिक्षणस्य उद्देश्यं भवति। अतः प्रारम्भिकसमये ज्ञानस्य विषये चर्चां कुर्मः एव। एतस्मिन् शिक्षण उद्देश्यानां सम्पर्के कस्य मतम् आसीत्, बेञ्जामिन् ब्लूम् महोदयस्य। बेञ्जामिन् ब्लूम् 1956 तमे वर्षे एव बेञ्जामिन् ब्लूम् महोदय एव शिक्षणस्य उद्देश्यानां सम्पर्के स्वस्य मतं प्रकाशितवान्। इत्युक्ते सः उक्तवान् एव ज्ञानात्मकपक्षे इत्युक्ते कन्जेक्टिव् डोमेन्, भावात्मकपक्षे इत्युक्ते एफेक्टिव् डोमेन् एवं मनोगत्यात्मकपक्षे इत्युक्ते साइकोमोटर् डोमेन् एवं प्रकारेण आङ्ग्लभाषा प्रकाशितवान् एव। किमस्ति ज्ञानात्मकपक्षः, भावात्मकपक्षः, मनोगत्यात्मकपक्षः, एतेषां विषये आगच्छन्तु सम्प्रति चर्चां कुर्मः एव। प्रारम्भिकसमये अस्ति ज्ञानात्मकपक्षः। शब्दस्य अर्थमेकवारं पश्यन्तु। अत्र एकः शब्दः अस्ति ज्ञानः, इत्युक्ते ज्ञानग्रहणात्मकं, ज्ञानग्रहणार्थं यत् किमपि अस्माकं कार्याणि भवन्ति तदेव उच्यते ज्ञानात्मकपक्षः इति। अर्थात् अध्ययनार्थं, ज्ञानस्य ग्रहणार्थं वयं यत्किमपि कुर्मः तदेव उच्यते ज्ञानात्मकः इति। ब्लूम् महोदय स्वपुस्तके किं वदति, ज्ञानात्मकशैक्षिक उद्देश्यानां वर्गीकरणम् इति शीर्षके ज्ञापितवान् यत् ज्ञानात्मक उद्देश्ये ज्ञानात्मकविकासे षड्वर्गाः सन्ति। छात्रस्य ज्ञानस्य वर्धनार्थम् अत्र बेञ्जामिन् ब्लूम् महोदय स्वस्य पुस्तके उल्लिखितवान्, छात्रस्य यदि ज्ञानस्य यदि वयं वर्धनं कर्तुम् इच्छामः तदर्थं किं करणीयम्, अस्माकं षड्वर्गाः सन्ति। ज्ञानात्मकपक्षस्य विकासार्थम् अर्थात् छात्रस्य ज्ञानस्य विकासार्थं षड्वर्गाः सन्ति। ते च के, ज्ञानं, बोधः, प्रयोगः, विश्लेषणं, संश्लेषणं, मूल्याङ्कनम्। इमे षड्वर्गाः एव तत्र सन्ति सन्निहिताः। इदानीम् एतेषां विषये चर्चां कुर्मः एव। कदाचित् प्रश्नः भवितुमर्हति, ब्लूम् महोदयस्य ज्ञानात्मकपक्षे कति वर्गाः सन्ति इति। तत्र भवन्तः षड्पक्षाः सन्ति इति लेखितुमपि शक्नुवन्ति एव। ज्ञानात्मकपक्षस्य षड्पक्षे एकवारं पश्यन्तु। प्रारम्भिकसमये अस्ति ज्ञानं, द्वितीयः बोधः, तृतीयः प्रयोगः, चतुर्थः विश्लेषणं, पञ्चमः संश्लेषणं, षष्ठः अस्ति मूल्याङ्कनं। पुनरेकवारं प्रदर्शयामि, भवन्तः पश्यन्तु। प्रारम्भिकसमये अस्ति ज्ञानं, द्वितीयः बोधः, तृतीयः प्रयोगः, चतुर्थः विश्लेषणं, पञ्चमः संश्लेषणं, षष्ठः अस्ति मूल्याङ्कनम्। एवं प्रकारेण बेञ्जामिन् ब्लूम् महोदयस्य ज्ञानात्मकपक्षे षड्पक्षाः सन्ति। प्रारम्भिकसमये किं ज्ञानम् इत्युक्ते किम् अस्ति, एकवारम् एतद् अवगच्छन्तु। ज्ञानम् इत्युक्ते कस्यचित् विषयस्य ज्ञानं। यथा भवन्तः यत्र एकम् उदाहरणम् अहं वदामि, अधः इति शब्दम् एकः बालकः शृणोति। सामान्यरूपेण लिखामि अत्र, भवन्तः अपि पश्यन्तु। प्रारम्भिकसमये अधः इति एकं शब्दम्, एतत्तु अधः बहु सरलं भवति। अन्य एकं शब्दं लिखामि, निकष इति एकं शब्दम् एकः बालकः शृणोति एव। एतत् किं भवति, ज्ञानं भवति। सः निकष इति शब्दं श्रुतवान्, तस्य ज्ञानम् अभवत् एव। निकष इति एकं शब्दम् अस्ति। द्वितीयः भवति प्रयोगः। इदानीं तस्य शब्दस्य प्रयोगः कथं भवति, स तदनन्तरम् अवगच्छति एव। यथा निकष इति शब्दस्य योगे द्वितीयविभक्ति, यथा विद्यालयं निकषा, स अवगच्छति। विद्यालयं निकषा किं भवति, मन्दिरम् अस्ति अथवा यत्किमपि अस्ति। अतः तस्य ज्ञानम् अभवत्। किं भवति न, निकष शब्दस्य योगे सर्वदा द्वितीयविभक्ति भवेत्। अतः सः किं करोति, अनन्तरं तस्य प्रयोगः करोति। तृतीयसोपाने अस्ति, पश्यन्तु। तृतीयसोपाने सः किं करोति, प्रयोगं करोति। मन्दिरं निकषा, विद्यालयः अस्ति, वृक्षं निकषा, छात्रः अस्ति, एवं प्रकारेण सः प्रयोगं करोति। परवर्ती समये सः किं करोति, विश्लेषणं करोति। विश्लेषणम् इत्युक्ते चतुर्थसोपाने सः पश्यति, अहं पूर्वं कथं वदन्, इदानीम् अहं कथं वदामि। पूर्वं तु अहं निकषयोगे षष्ठीविभक्ति कुर्वन् आसम्, यथा विद्यालयस्य निकषः, मन्दिरस्य निकषः, छात्रस्य निकषः, एवं तु अहं पूर्वं नाम वदन् आसम्। इदानीम् अहं किं करोमि, तत्र तथा न वदामि। यथा विश्लेषणम् इत्युक्ते किं करोमि, नाम विद्यालयं निकषः, इदानीं शुद्धरूपेण वदामि। विद्यालयं निकषः, छात्रं निकषः, मन्दिरं निकषः, पुरुषं निकषः, एवं प्रकारेण तु द्वितीयव्यक्तिप्रयोगं करोमि। इत्युक्ते विश्लेषणं करोति। पूर्वं मम कथनं कथम् आसीत्, इदानीं मम कथनं कथम् अस्ति, तद्भवति चतुर्थसोपाने। पञ्चमसोपाने अस्ति संश्लेषणं। संश्लेषणं मध्ये सः किं करोति,
अन्ये जनाः कथं वाक्यं वदन्ति, यथा मातरं निकषा पितरं निकषा एवं प्रकारेण अन्यजनानां वाक्यं कीदृशमस्ति, मद्वाक्यं कीदृशमस्ति, एतस्य संश्लेषणसोपानेव पश्यति एव। परवर्ती समये अस्ति मूल्याङ्कनं, मूल्याङ्कने स तादृशानि इतोपि वाक्यानि वक्तुम् इच्छति एव, तत्र परिवर्तनानि करोति अपि। निकष इति शब्दं व्यवहृत्य नूतनानि अपि वाक्यानि वक्तुम् इच्छति, इतोपि तत्र कुत्र कुत्र अशुद्धता वर्तते तदपि स मूल्याङ्कनं करोति। अतः एवं प्रकारेण वक्तुं शक्नुमः प्रत्येकस्य एव शिक्षणक्षेत्रे प्रत्येकबिन्दुविषये यदा कदा वयं चर्चां कुर्मः तथा किं भवति नाम एवं प्रकारेण तत्र प्रत्येकबिन्दुः विषये अपि एवं प्रकारेण चर्चां भवति। यथा वयं लघुबालानां कृते वदामः, किं वदामः नाम तेषां कृते संख्याज्ञानं वयं दद्मः एव। प्रारम्भिकसमये वयम् 1 2 3 4 एतत् वदामः एव, तत्र संशयः नास्ति एव, तत्र आङ्ग्लो हिन्दी एवं प्रकारेण भवत्येव। प्रारम्भिकसमये वदामः 1 2 3 4 5 एवं प्रकारेण तु प्रारम्भिकसमये वदामः एव तेषां कृते संख्यायाः ज्ञानात् परं ते अवगच्छन्ति। अच्छा, एकम् इत्युक्ते आङ्ग्लभाषा एवं भवति, देवनागरीलिपि एतद् भवति। परवर्ती समये सः स्वयं प्रयोगं करोति, एकम् इति लिखति पुनश्च एकम् इति लिखति एव, एतत् सर्वं तस्य ज्ञानस्य वर्धनं भवति। परवर्ती समये स्वयं विश्लेषणं करोति, पूर्वम् अहं कथम् आसम्, इदानीम् अहं कथम् अस्मि। परवर्ती समये संश्लेषणं करोति, अनन्तरं मूल्याङ्कनं करोति। अर्थात् वक्तुं शक्नुमः एव एतत् सर्वे किं भवन्ति, शिक्षणस्य अस्माकं ज्ञानात्मकपक्षे षड्पक्षाः एव सन्ति इति। परवर्ती अस्ति भावात्मकपक्ष। पूर्वं तु चर्चा कृतवन्तः एव ज्ञानात्मकपक्षविषये, सम्प्रति भावात्मकपक्षं पश्यन्तु। शब्दस्य अर्थमेव एकवारं प्रारम्भिकसमये अवगच्छतु, अनन्तरं विषयं प्रति गच्छामः। भावः भावात्मकपक्षः इत्युक्ते तत्र एकं शब्दम् आगच्छति भाव इति। भाव इत्युक्ते भावना इति अवगच्छन्तु, चिन्तनम् इति अवगच्छन्तु। यथा अहम् इदानीम् एकं नूतनं शब्दं वदामि, किलाटः इति शब्दमिति वदामि, किलाटः इति। किलाटः इति शब्दं श्रुत्वा भवतां मनसि किम् आगच्छति, कीदृशी भावना आगच्छति, तदेव मुख्यं भवति। तथैव अत्र किं वदति तदेकवारं वयम् अवगच्छामः। भावात्मकपक्षे अभिवृद्धि, मूल्य, रुचि, प्रशंसा, सम्बन्ध, उद्देश्यानि सम्मिलितानि सन्ति। शिक्षकस्य कर्तव्यमिदं यत् सः भावात्मक उद्देश्येन छात्राणां भावात्मकपक्षस्य रुचीनां, संवेगानां, मनोवृत्तीनां, स्थायीभावानां च अधिकाधिकविकासं कुर्यात्। अर्थात् अत्र मुख्यं लक्ष्यं शिक्षकस्य किं भवति, कदाचित् छात्रस्य यथा संस्कृतमिति शब्दं श्रुत्वा यदा वयं गच्छामः विद्यालयं प्रति, विद्यालये छात्राणां कदाचित् संस्कृतं पठितुम् इच्छा न भवति। अतः संस्कृतमिति शब्दं श्रुत्वा छात्रस्य मनसि यथा इच्छा न आगच्छति, किन्तु तस्मिन् समये यदि वदामः इदानीं वयं क्रीडितुं गच्छामः, क्रीडार्थं गच्छामः, तस्मिन् समये छात्रस्य मनसि कीदृशी आनन्दः आगच्छति। अर्थात् क्रीडा संस्कृत एतत् शब्दद्वयं श्रुत्वा छात्रस्य मनसि भिन्नभिन्नभावना आगच्छति। अतः अत्र वदति नाम संस्कृतमिति श्रुत्वा छात्रस्य यथा आनन्दितः भवेत्, यद्यपि तस्य मनसि किं प्रारम्भिकसमये रुचि न उत्पादनं भवति, अतः तस्य मनसि कथं रुचि उत्पादनं भविष्यति, सा रुचि पुनश्च कथं स्थायीरूपेण भविष्यति, एतदेव अस्माकं भावात्मकपक्षे एव मुख्यं लक्ष्यं भवति एव। पश्यन्तु तत्र किं वदति, एतस्यापि षड्भागाः सन्ति। यथा प्रारम्भिकसमये ग्रहणं, द्वितीयं भवति अनुक्रिया, तृतीये सन्तोषः, चतुर्थे अनुमूलनं, पञ्चमे चिन्तनं, षष्ठे व्यवस्था। एवं प्रकारेण षड्सु भागेषु एवमपि भागः विभक्तः अस्ति एव। आगच्छन्तु प्रारम्भिकसमये आरम्भं कुर्मः। एतस्यापि किं सन्ति, षड्भागाः सन्ति। यथा प्रारम्भिकसमये किम् अस्ति, ग्रहणम् इति अस्ति। ग्रहणम् इत्युक्ते विषयग्रहणम् इति अवगच्छन्तु एव। ग्रहणम् अर्थात् विषयग्रहणं। यथा अहम् इदानीं कक्षां प्रति गत्वा किं वदामि, छात्रः अद्य वयं कारकम् इति विषयं पठामः, क्षम्यतां काकरम् इति अभवत्। किं वदामः, वयं पठामः अद्य कारकम् इति विषयं पठामः। कदाचित् छात्रः व्याकरणं पठितुं तथा उत्साहं न प्रदर्शयन्ति, यथा कथा पठितुं नाम उत्साहं प्रदर्शयन्ति। अतः अहं तत्र गत्वा किम् उक्तवान्, कारकम् इति पठामि इति अहं तेभ्यः छात्रेभ्यः उक्तवान् एव। एतत् सत्यघटना एव अस्ति। महाविद्यालये गत्वा एवमेव उक्तवान्, अद्य छात्रमित्राणि कारकप्रकरणं पठामः इति। इदानीं छात्राणां मुखम् अहं दृष्टवान्, अरे छात्राः तु इच्छामेव न कुर्वन्ति, यद्यपि तेषां सिलेबस् मध्ये अस्ति कारकप्रकरणम् इति, तथापि ते पठितुम् इच्छुकाः न सन्ति। अनन्तरं तत्र किं करणीयम्, अनुक्रिया। अनुक्रिया इति छात्राणां प्रतिक्रिया तत्र भवति। ते कदाचित् इच्छां न प्रदर्शयन्ति, कदाचित् ते इच्छां
तेषु केचन छात्राः आसन् ये खलु उत्साहं दर्शितवन्तः, हां वयं तु पठितुम् इच्छामः, किन्तु बहवः छात्राः तादृशाः आसन् ये खलु कारकं पठितुमेव न इष्टवन्तः। यतोहि तत्र किम् अन्ये अपि विषयाः सन्ति, यथा मेघदूतम् इति अस्ति, शिशुपालः अस्ति, हितोपदेशः अस्ति, अतः कथा पठितुं ते इच्छन्ति, ते न इच्छन्ति व्याकरणं पठितुम्। अतः ते छात्राः प्रतिक्रियां दर्शयन्ति, अनुक्रियां दर्शयन्ति। अनुक्रिया यदा वयं प्राप्नुमः तत्र अस्माकं किं भवेत्, तेषां क्रियायाः परिवर्तनं यथा कथञ्चित् भवेत्। तदर्थम् अस्माकं किं करणीयं, तेषां मनसि किञ्चित् भिन्नता आनेतव्यम्, अर्थात् कारक इति विषयस्य महत्त्वं वक्तव्यम्। अहम् उक्तवान् एव, भवन्तः कारकम् इति शब्दं श्रुत्वा इदानीं किं चिन्तयन्ति, कष्टमस्ति इति चिन्तयन्ति वा, आगच्छन्ति इदानीं कारकस्य महत्त्वं प्रारम्भिकसमये उक्तवान्। वाक्यस्य निर्माणार्थं कारकस्य भूमिका अत्यन्तं महत्त्वपूर्णं भवति। यदि शुद्धं वाक्यं भवन्तः लेखितुम् इच्छन्ति, कारकविषये तु अवश्यं पठनीयम्। अनन्तरं तेषां मुखस्य किम् आगच्छति, सन्तोषः आगच्छति। ते किञ्चित् चिन्तयन्ति, न इदानीं तु कारकम् अस्माकं पठनीयमेव। परवर्ती समये यदा कदापि ते कारकमिति शब्दं श्रुत्वा इदानीं चिन्तितवन्तः, न इदानीं तु अस्माकं कारकमिति पठनीयम्, अत्र तु बहु उपादेयः विषयाः सन्ति इति, अथवा संस्कृतमिति शब्दं श्रुत्वा छात्राः कदाचित् इच्छुकाः न भविष्यन्ति। तथापि तेषां मनसि उत्साहवर्धनार्थं संस्कृते हितोपदेशस्य कथाः सन्ति, अथवा पञ्चतन्त्रस्य कथाः सन्ति, एकाम् अथवा कथाद्वयमपि छात्रान् श्रावयित्वा वयं संस्कृतस्य महत्त्वं बोधयितुं शक्नुमः, प्रतिक्रियायां परिवर्तनम् आनेतुं शक्नुमः। अनन्तरं तेषां मनसि किम् आगच्छति, सन्तोषः आगच्छति, ते सन्तुष्टाः भवन्ति, न कारकं पठामः, संस्कृतं पठामः इति ते चिन्तयिष्यन्ति एव। परवर्ती समये अस्ति अनुमूलनम्। अनुमूलनम् अर्थात् तेषां मनसि यद् सन्तोषः आगच्छति तदपि चिरस्थायी रूपेण भवेत् एव, अन्यथा तेषां मनसि चिन्तनम् आगच्छति संस्कृतं सरलम् इति, किन्तु तद् यदि वयं सम्यक् रूपेण तेषां मनसि यदि न स्थापयामः आजीवनं, तर्हि प्रतिकक्षायाम् एव किं भवति, तेषां मनसि आगमिष्यति एव, न संस्कृतं कष्टं कष्टं कष्टम् इति। अतः अनुमूलनं तत्र करणीयमेव। परवर्ती समये अस्ति चिन्तनं। यदा सः किं करोति, संस्कृतं विषये तस्य चिरस्थायी भवति, स यत् संस्कृतं सरलम् अस्ति इति सः तस्य मनसि चिरस्थायी भावना भवति। अनन्तरम् इदानीं सः किं करिष्यति, चिन्तनं करिष्यति, संस्कृतेन एव चिन्तनं करिष्यति, अथवा संस्कृतभाषाविषयेषु परिवर्तनं, चिन्तनानि आनयस्यति एव। परवर्ती समये तस्य उत्साहं दृष्ट्वा वयं किं कुर्मः, व्यवस्थामेव कुर्मः। षष्ठसोपानम् अस्ति, परवर्ती समये व्यवस्था इति, अर्थात् प्रारम्भिकसमये छात्रः विषयं शृणोति, एकवारं पुनश्च वदामि, प्रारम्भिकसमये छात्रः विषयं शृणोति, विषयं श्रुत्वा कदाचित् सः इच्छुकः न भवति, अतः सः किं करोति, प्रतिक्रियाम् अथवा अनुक्रियां दर्शयति। अनुक्रियां दृष्ट्वा वयं तेषां मनसि परिवर्तनम् आनेतुं किं कुर्मः, उत्तमः कथा वक्तुं शक्नुमः, अथवा तस्य मनसि परिवर्तनं यथा कथञ्चित् भवेत् तदर्थं वयं किमपि कार्यं कुर्मः, तस्य महत्त्वम् इत्यादिकं वक्तुमपि शक्नुमः। येन छात्रः सन्तोषः भवति। इदानीं सन्तुष्टः छात्रः स्य मनसि संस्कृतं सरलम् अथवा सः विषयः सरलं, तस्य महत्त्वं चिरस्थायी यथा भविष्यति तदर्थमपि अस्माकं प्रयासं करणीयम्। अनन्तरं सः तस्मिन् विषये चिन्तनं करिष्यति, चिन्तनात् परं पुनश्च आवश्यकता व्यवस्थामपि वयं कुर्मः। यदि सः संस्कृतं सरलम् इति ज्ञातवान्, तस्य उदाहरणम् इत्यादिकं दत्वा साक्षात् वयं विषये प्रवेशं कुर्मः, तेन बहु लाभः अस्माकं कृते भवति एव। भावात्मकपक्षे षड्पक्षाः सन्ति, ये खलु ग्रहणम्, अनुक्रिया, सन्तोषः, अनुमूलनं, चिन्तनं, व्यवस्था। परवर्ती अथवा अन्तिमम् एव सोपानं भवति मनोगत्यात्मकपक्षः इति। मनोगत्यात्मकपक्षविषये नाम भिन्नभिन्नमतद्वयं भवति। एकः षड्पक्षाः सन्ति इति वदति, पुनश्च अन्य एकः महोदयः पञ्चभागाः सन्ति इति वदति। अतः चिन्ता नास्ति, वयं चर्चां कुर्मः उभयोः विषये। प्रारम्भिकसमये किम् अस्ति, बेञ्जामिन् ब्लूम् महोदयस्य मतं भवति मनोगत्यात्मकपक्षविषये। उद्दीपनं षड्वर्गाः सन्ति, बेञ्जामिन् ब्लूम् महोदयः वदति अत्र षड्पक्षाः सन्ति। अनन्तरम् अस्ति कार्यकरणं, नियन्त्रणं, समायोजनं, स्वाभाविकरणम् अथवा स्वभावः। क्षम्यतां, स्वाभाविकरणम् अत्र स्वाभाविक अभवत् एव, स्वाभाविकरणम् अनन्तरं स्वभावः, एवं प्रकारेण तत्र षड्भागाः सन्ति एव। तथैव अन्य एकः महोदयः अस्ति सिम्स्रन् पुनश्च किल्वर् महोदय, एतेषां महोदयानां मतं भवति मनोगत्यात्मकपक्षे पञ्चभागेषु विभक्तः, अर्थात् प्रत्यक्षीकरणं, व्यवस्था, निर्देशानुत्मिका, क्रिया, कार्यप्रणाली, जटिलप्रत्यक्ष अनुक्रिया। मनोगत्यात्मकपक्षे इत्युक्ते मनमध्ये परिवर्तनं तदेव चिन्तयन्तु एव। आगच्छन्तु मनोगत्यात्मकप्रारम्भिकसमये पञ्चप्रख्याः ये सन्ति तान् एकवारं पश्यामः, यतो एते एव अधिकाधिकमहत्त्वपूर्णाः भवन्ति एव। प्रत्यक्षीकरणम् इत्युक्ते एकः विषयः अस्ति, तस्य विषयस्य प्रत्यक्षीकरणं प्राक्टिकल् कृत्वा दर्शनीयं, छात्राणां मनसि एव परिवर्तनीयं।
मनसि यद् कष्टम् अथवा सरलम् इति विषयः भवति तदेव तत् कथं वयं परिवर्तनं कुर्मः तदेव एतस्य लक्ष्यं भवति। प्रत्यक्षीकरणम् इत्युक्ते प्राक्टिकल् कृत्वा दर्शयामः, परवर्तिसमये व्यवस्थां कुर्मः, पुनश्च निर्देशात्मक अनुक्रिया कुर्मः, कार्यप्रणाली पश्यामः, अनन्तरं जटिलप्रत्यक्ष अनुक्रियामपि कुर्मः। एवं प्रकारेण मनोगत्यात्मकस्य अपि पञ्चपक्षाः सन्ति। इदानीम् एतस्मिन् सन्दर्भे एव वयं किं कुर्मः, केचन महत्त्वपूर्णाः प्रश्नाः सन्ति, तान् एव चर्चाम् एकवारं कुर्मः। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। लक्ष्यं संस्कृतं ज्ञानं महत्त्वं। समीचीनम् उत्तरं ये जानन्ति वक्तुं शक्नुवन्ति एव। डेस् विना भाषाशिक्षायाः उद्देश्यं पूर्णं न भवति। अत्र समीचीनम् उत्तरं किं भवितुम् अर्हति? लक्ष्यं संस्कृतं ज्ञानं महत्त्वम्। अत्र पश्यामः चेत् सम्यक् विकल्पः भवति। यथा प्रत्येककार्यस्य अस्माकं मुख्य उद्देश्यं तु भवति, ततः पूर्वं किं भवति, ततः पूर्वं ते लक्ष्यं विना किं भवति, कस्यपि कार्यस्य उद्देश्यं पूर्णं न भवति। यथा प्रारम्भिकसमये अत्र भवन्तः द्रष्टुम् अर्हन्ति, वयं किम् उक्तवन्तः इत्युक्ते उद्देश्यम् इति शब्दः दिशां दर्शयति, लक्ष्यं प्रति प्रेरयति। एतद् वयं प्रारम्भिकसमये एव उक्तवन्तः एव। अतः लक्ष्यं विना कस्यपि कार्यस्य उद्देश्यं पूर्णं न भवति। अस्माकं लक्ष्यं किम् अस्ति एतत् प्रारम्भिकसमये द्रष्टव्यं, तदनन्तरम् अस्माकं कार्यं करणीयमेव। परवर्ती प्रश्नः अस्ति, संस्कृतशिक्षणस्य उद्देश्यानां निर्धारणसमये त्रयः पक्षाः सन्ति, अधस्तनेषु कः न उपयुक्तः पक्षः? मनोवैज्ञानिकपक्षः, भावात्मकपक्षः, ज्ञानात्मकपक्षः अथवा मनोगत्यात्मकपक्षः? पश्यामः चेत् तत्र समीचीनम् उत्तरं भवति मनोवैज्ञानिकपक्षः इति। यतोहि ज्ञानात्मकपक्षः अस्ति, भावात्मकपक्षः अस्ति, मनोगत्यात्मकपक्षः अस्ति। एतेषां विषये एव महोदय बेञ्जामिन् ब्लूम् महोदय एतेषां विषये एव स्वस्य मतं प्रकाशयति 1956 तमवर्षे एव। अस्तु, शिक्षणस्य कति उद्देश्यानि भवति? 3, 4, 5, 6। शिक्षणस्य कति उद्देश्यानि सन्ति? पश्यामः चेत् अत्र समीचीनविकल्पः भवति शिक्षणस्य एव उद्देश्यत्रयं। ज्ञानात्मक प्रारम्भिकसमये आगच्छति ज्ञानः, तदनन्तरम् अस्ति भावः, तृतीयः अस्ति मनोगत्यात्मकः अथवा संस्कृत इति पृच्छति चेत् तत्र भवन्तः कौशलात्मक इति लेखितुं शक्नुवन्ति एव। अतः सम्यक् विकल्पः अत्र किं भवति? त्रयः इति। गतवर्षे अयं प्रश्नः आसीत् CHT 22 मध्ये एव। परवर्ती प्रश्नं प्रति गच्छामः। ब्लूम् महोदयानुसारं ज्ञानात्मकपक्षे कति सोपानानि सन्ति? 3, 4, 5, 6। तत्र पश्यामः चेत् सम्यक् विकल्पः भवति 6 पक्षाः सन्ति। अयं प्रश्नः अपि आसीत् एव CHT मध्ये। एकवारं सोपानानि वदामि एव, भवन्तः अपि एतत् स्मरणे स्थापयतु, कानि 6 सोपानानि। प्रारम्भिकसमये भवति ज्ञानम्, एतत् स्मरणे सर्वेषां भवेत् एव। प्रारम्भिकसमये किम् अस्ति? ज्ञानं। द्वितीयः अस्ति बोधः। परवर्तिसमये तृतीयः भवति किं? प्रयोगः। सम्पूर्णं न लिखामि। परवर्तिसमये अस्ति विश्लेषणं, पुनश्च अस्ति संश्लेषणं, अन्तिमे अस्ति मूल्याङ्कनम्। अतः एवं प्रकारेण 6 सोपानानि सन्ति इति वयं वक्तुम् एव शक्नुमः एव। परवर्ती प्रश्नं प्रति गच्छामः। प्रियङ्का लघुशिशूनां कृते सिंहस्य कथा वदति, अनेन शिशूनां कस्मिन् क्षेत्रे विकासः भविष्यति? अत्र सम्यक् विकल्पः भवति ज्ञानात्मक उद्देश्यम्। एतत्तु वयं पूर्वमेव चर्चां कृतवन्तः, अतः अस्मिन् प्रसङ्गे पुनश्च अहं चर्चां न करोमि। परवर्ती प्रश्नं पश्यन्तु। कदा ब्लूम् महोदय शैक्षिक उद्देश्यानां विषये स्वमतं दत्तवान्? 1954, 2001, 1956, 58। पश्यामः चेत् तत्र सम्यक् विकल्पः भवति 1956 तमवर्षे एव बेञ्जामिन् ब्लूम् महोदय शैक्षिक उद्देश्यानां सम्पर्के स्वमतं प्रकाशितवान्। ज्ञानात्मकपक्षस्य सर्वोत्तमपक्षस्य नाम किं? ज्ञानं, संश्लेषणं, विश्लेषणं, मूल्याङ्कनं। सर्वोत्तमपक्षः भवति एव मूल्याङ्कनम्। अतः समुचितविकल्पः अत्र किं भवति? मूल्याङ्कनम् इति। अतः सम्यक् विकल्पः अत्र मूल्याङ्कनम् इति भवति एव। मित्राणि, एतदेव अद्यतनसत्रम् आसीत्, यत्र वयं काञ्चन नूतनान् प्रश्नान् अभ्यासं कृतवन्तः, पुनश्च एतस्मिन् विषये शिक्षण उद्देश्यानां सम्पर्कम् अपि चर्चितवन्तः। अग्रिमसत्रे पुनश्च मिलामः। तावत्पर्यन्तं विरमामि। जयतु भारतं, वतु संस्कृतं, वन्दे मातरं। धन्यवादः मित्राणि, नमस्कारः, शुभरात्रि।